welcome back to our channel, and today we will be telling Sahasranam whatever we learned from Sahasranam. And I'm gonna recite Sahasranam whatever I have learned. Yes. And Vedu also. Am I right? Am I right? Am I right? First tell me, sir. Am I right? Yeah, let's try. Don't use baby voice. Use a normal voice. No. Shant. Om Shuklam Bharadanam Vishnum Shashivarnam Chaturbhujam Prasannavadanandhyaye Sarva Vighno Vishantaye Vyasam Vasishthanuktaram Shaktai Purnamakalmasham Kalashanatmajam Vande Shukdatam Taponidhim Vyasaya Vishnu Rupaya Vyasa Rupaya Vishname Namo Vai Brahman Daya Vashishthaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane Salaika Rupa Rupaya Vishname Sarva Jishname Yasya Smarana Matrina Janma Samsara Vandhanat Vimuchyate Namastasmai Vishnave Prabha Vishnave Om Namo Vishnave Prabha Vishnave Shri Vaishampaya Nauvacha Shutva Dharmana Sheshena Pavanani Cha Sarvashah Yudhishthira Shanta Navam Punareva Abhyabhashata Yudhishthira Uvacha Kimekam Daivatam Loke Kimva Pegam Parayanam सुवंतकं कमर्चन्तक प्राप्नयुर्मानवाशुभं को धर्मः सर्वधर्मानां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् श्री भीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषस्ततोतितः तमेवच्चार्चयन् नित्यं भक्त्या पुरुषं अव्ययम् ध्यायन् सुवर्णमस्त्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्तनं लोकनाथं महद्भूतं सर्वभूतभवभवम् एष मे सर्वधर्मानां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्वच्चेण नरस्सदा परं यो महत्तेजः परं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् देवतं देवतानां च भूतानां यो गयः पिता यतः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेवायुगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महर्षिः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महर्षिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नवाविपुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुर्तिबीजं देवकीनन्दनसृष्टेति शक्तिः उद्भवक्षोभनो देवेति परमो मन्त्रः शङ्खवृन्दन्दकीचक्रीतिकीलकं शाङ्गधन्वागदाधरिति अस्त्रं रथङ्गपाणिरक्षोभयति नेत्रं त्रिसामः सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुस्तुदर्शनकाल इति दिगबन्धः
श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्त्रनाम जपे विनियोगः ध्यानम् शिरोधन्वत् प्रदेशे शुचिमणि विलसद शैकते मौक्तिकानाम् माला क्लुप्ता सनस्त स्फटिक विनिभय मौक्तिकैर्मन्दिताङ्गः शुभ्रैरभ्रैरतभैरुपरि विरचितैः क्लेशमुक्तवर्षैः आनन्दीना पुनिया दलिनलिना गदा सङ्गपानैर्मुकुन्दः भूपादो यस्य नाभिर्व्यदसुरनीलस्कन्द सूर्यावचनेन्द्रे कनावास शिरोधौमुगम्बिधानो यस्य वास्ते हि अम्बधिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वं दैत्यैः चित्रं रं रं यते तं त्रिभुवन वपुषं विष्णुमीशं नमामि ओम नमो भगवते वासुदेवाय शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं लक्ष्मीकांतं कमलनयनं योगिध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीठकौशेयवासं श्रीवत्संगं कौस्तुभोद्भासिताङ्गं पुण्योपीठं पुण्डरीकाक्षं विष्णुं वंदे सर्वलोकैकनाथं नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे सर्वजिष्णवे ससङ्गचक्रं सकरीटकुण्डलं सपीठवस्त्रं सरसुरेहूक्षणं सहारवक्षस्थलशोभि कौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनामं बुद्धश्यामा मायताक्षं मलंगुतं चंद्राराण चतुर्बाहुं श्रीवत्सांगीतवक्षणं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ओम भूत ओम विश्वं विष्णुर्वशत्कारो भूतभव्य भवत्प्रभुः भूताकृत भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमगातिः नारसिंहावपुश्रीमान् केशव पुरुषोत्तमा सर्वशिवास्थानुर्भूतादेन्द्रव्ययः If you finish it by this Navaratri yeah. and you tell me on the Sahara. 5 days. Okay. If you complete this challenge on the Sahara, today is the first day of Navaratri, 17th, right? So if you complete that on the Sahara day, if you tell me whole, I will give you whatever you want. On the camera challenge. Daddy, listen, bhaiya want. You can ask anything. I will not say simple this thing that why you want. I will simply just give you. That's it. But mama already gave me a challenge. She told if I learn Sahasranam, she will give me $1,000. Okay, then that also you will get if mama has promised you. Then okay so bye. I accept the challenge. Shake. Deal. Deal.